षट पंचाशम संभाषणम युवक मंडले सम्मान किं भोः मंत्री इव विलंबेन आगच्छति क्षम्यताम विलंबः अभवत् गजः इव मंदं चलित्वा आगतवान् वा अहं किं करवाणि अहं नगरयानेन आगतवान् तद्यानं कूर्मः इव मंदं चलति स्म पानीयं किमपि अपेक्षितं वा अथवा केवलं जल्पति भवान् कृपणः इव वचनेन एव समापयति अथवा किमपि खादितुम् किं रे बतासुरः इव सदा खादितुमिति वदति भवतु आगमन कारणं निवेदयतु अम्ब देवराजः आगतवान् खाद्यम् आनयतु अस्माकं स्नेहितः वादिराजः अस्ति खलु सः कालिदासः इव काव्यं लिखति शाहरुख खान इव अभिनयति हरिवंशराय बच्चनः इव लेखं लिखति नरेन्द्र कोहली इव उपन्यासं लिखति एवं बहु प्रसिद्धः अस्ति इति तर्हि किं कुर्मः इति वदति तम अस्माकं युवकमण्डले सम्मानयामः किम् युवकमण्डले चर्चयामः अन्ये अङ्गीकुर्वन्ति चेत् ममापि अङ्गीकारः एव भवान् तस्य विषयम् उपस्थापयतु अस्तु तर्हि श्वः मेलिष्यामि